अनन्तराश्रम योग्यता सिद्ध्यर्थं आदौ श्वशुरदत्तनूतन द्वितीय सुवर्ण यज्ञोपवेद धारणमहं करिष्ये आराधनाख्यं कर्म करिष्ये संकल्प्य यज्ञोपवीतमावाहयामि ओम भुवः यज्ञोपवेदं प्रतिष्ठापयामि ओम सुवः यज्ञोपवीतमावाहयामि ओम भूर्भुवः स्वः यज्ञोपवेदमावाहयामि विचक्रमे त्रेधा निदते पदं सम्पूर्णमस्य भागं सुरे वेद देवताभ्यो नमः श्रीमन्नारायणमावाक्या यज्ञोपवेद देवताभ्यो नमः अर्घ्यं समर्पयामि पाद्यं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिक स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि ऊर्ध्वपुण्ड्रान् धारयामि दिव्यश्रीचन्दनं समर्पयामि दिव्यश्रीचन्दनं समर्पयामि हरिद्रादि कुङ्कुमादि परिमलद्रव्याणि समर्पयामि सुपरिमल धूपमाघ्रापयामि प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि सद्यस्कार कदली फलं निवेदयामि मोक्ष परिशिच्य शोचनदाहन प्लावनाभिरुसो ओम देवस्य त्वासवेदप्रदवे स्विनो बाहुभ्यां भूष्णहस्ताभ्यामाददे मध्ये मध्ये पानीयं समर्पयामि उत्तराभूषणं समर्पयामि प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि सुवर्णमन्त्रपुष्पदक्षिणां समर्पयामि नीराजनदीपं अतो देवा अवन्दनो यतो विष्णुर्विचक्रमे सप्तधामभिः पुष्पफलदक्षिणां समर्पयामि विराजं श्रीर्याजनो गृहे लक्ष्मीराष्ट्रस्य यामुखेतया मासगोत्रजामसि गोविन्द गोविन्द श्रीनिवास गोविन्द गोविन्द ध्यानावाहनादि षोडशोपचार पूजया आवाहित अष्टाक्षर्य श्रीमन्नारायण सुप्रीताः सुप्रसन्नान् भवन्तु देवस्य आचमनीयं दत्त्वा आपप्पनन्तु पृथिवीं पृथिवी भूता पुनातु माम् ब्रह्मणस्पतिर्ब्रह्मभूता पुनातु विष्णोरराटमसीति मन्त्रेण यज्ञोपवीतधारणं करिष्ये विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोस्योरसि विष्णु ध्रुवमसि वैष्णवमसि विष्णवे त्वा यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यच्छायं पुरस्तात् श्यमग्र्यं प्रतिमञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोश्चप्रेस्तोरसि विष्णु ध्रुवमसि वैष्णवमसि विष्णवे त्वा यज्ञोपवीतं परमं पवित्रं పరమ పవిత్రమైన యజ్ఞోపవీతములు దర్శనమిస్తున్నాయి. అందరూ నమస్కారం చేసుకోండి. యాజమని గురు లక్ష్మీ నరసింహస్వామి కళ్యాణోత్సవంలో యజ్ఞోపవీత ధారణ జరుగుతోంది. గోవింద గోవింద లక్ష్మీ నారసింహస్వామి గోవింద आयुष्यमग्र्यं प्रतिमञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः गोविन्द लक्ष्मीनारसिंहस्वामि गोविन्द రెండు చేతులు పైకెత్తి గట్టిగా కరతాళ ధ్వనులు. యజ్ఞోపవీత ధారణ జరుగుతోంది. రెండు చేతులు పైకెత్తి గట్టిగా కరతాళ ధ్వనులు చేయాలి. యజ్ఞోపవీత ధారణ ముహూర్త శుభ ముహూర్తో అస్తు. వైష్ణవాన్ పాంచరాత్రాగమ శాస్త్ర కోవిదాన్ प्रेषयित्वा दक्षिणताम्बूलादिकं दर्शयित्वा विष्णोर्नुकं दाभ्याम् अभिमन्त्र्य विष्णोर्नुकं वीर्याणि प्रवोचय्य पार्थिवानि विममेरजागुंसियो यदुत्तरगुं सदस्तं विचक्रमानस्त्रेदोर्गायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोस्तत्रेस्तो विष्णो स्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा दातारङ्गत्वा ब्रुवते चतुस्सागरपर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु अनन्तवेदशाकाध्यायिने ब्रह्मशर्मणे आदिनारायणाय साकार पंचार्षेय प्रवरान्
సమన్విత అచ్యుత గోత్రోద్భవస్య అచ్యుత గోత్రోద్భవాయ చతుర్దశ భువనాధీశ్వరాయ కోటి బ్రహ్మాండ నాయకాయ తత్వాతీతాయ నిష్కలంక స్వరూపాయ సురాసురార్చిత పాదపద్మయుగలాయ లోకోన్నత పవిత్రాయ ఆతత్రాణపరాయణాయ